अत्र सर्वनाम्नस्याढ्रस्वश्च इति सूत्रमाधारीकृत्य मनोरमायां यदुक्तं तत् यथामति प्रतिपादयामि। तत्र पूर्वं कौमुद्याम् अर्थः उक्तः अस्ति आवन्तात् सर्वनाम्नः परस्य ङिद्वचनस्य स्यात् स्याद् आपश्च ह्रस्वः इति। सर्वा ङे इति स्थिते तत्र याड् भवति ततः क्षम्यतां स्याडागमः भवति आपः ह्रस्वः भवति सर्वस्य इति सिद्ध्यति इति कौमुद्यां प्रक्रिया उक्ता अस्ति। तत्र मनोरमायाम् इयं शङ्का उत्थापिता अस्ति। अत्र केचन प्राचीनाः एवं वदन्ति सर्वनाम्नस्याढ्रस्वश्च इति स्याड् विधानं ह्रस्वविधानं च मास्तु सर्वनाम्नः असुङ्च इत्येव न्यासः क्रियताम्। तावदैव सर्वनाम्नो सुङ्च सर्वनाम्नः असुङ्च इति न्यासः क्रियते। इदानीं सर्वा इति आबद्धः शब्दः तस्मात् चतुर्थे एकवचने ङे इति स्थिते तत्र याडापः इति सूत्रेण याडागमः भविष्यति। नाम याट् एवम् अत्र असुङ्गादेशः भविष्यति इत्यतः तत्र सर्वा ङे इति स्थिते तत्र अन्तरङ्गत्वात् पूर्वं याड् भविष्यति। नाम सर्वनामसंज्ञासापेक्षत्वेन असुङ्गः बहिरङ्गत्वात् तदपेक्षया अन्तरङ्गत्वात् पूर्वं याड् भविष्यति। सर्वा या तत्र वृद्धिः सर्वा यै इति स्थिते इदानीम् आकारस्य असुङ्गादेशः सर्वा इत्यत्र आकारः निवृत्तः अस् इति आगच्छति। सर्वस् यै सर्वस्यै इति सिद्ध्यति। एवञ्च स्यात्करणं ह्रस्वविधानं च व्यर्थम् इति तेषाम् आक्षेपः। तत्र दीक्षितः समाधानं वदति एवं सति सर्वस्य इत्यत्र सिद्धिः भवति चेदपि अमुष्यै इत्यादि न सिद्ध्येत् इति। अत्र एवं चिन्ता सर्वस्य इति सिद्धावपि अमुष्यै इत्यादि न सिद्ध्येत् इत्युक्तं। नाम अमुष्यै इत्यत्र सिद्धान्तप्रक्रिया एवं वक्तव्या अस्ति। अधशब्दात् स्त्रीत्वविवक्षायां तत्र त्यदाद्यत्वं पररूपं भवति ततः टाप् भवति। अदा इत्यस्मात् ङे प्रत्यये तत्र स्याटि सति आपः ह्रस्वे सति ततः अदसोसेर्धातुदोमः इत्यनेन मुत्वे तदनन्तरम् आदेशप्रत्ययोः इत्यनेन षत्वे च सति अमुष्य इति रूपं सिद्ध्यति इति स्थितिः। इदानीं प्राचीनोक्तप्रक्रियायाम् अर्थात् असुन्यासपक्षे कथं भवति अदा ए इत्यस्याम् अवस्थायां पूर्वं याडागमः भविष्यति अदा यै इति जाते। इदानीम् अत्र असुङ्गादेशः कृतश्चेत् अदस् इति भविष्यति। इदानीम् अदस् इत्यस्याम् अवस्थायां मुत्वं अदस्यै इति जातेपि तत्र मुत्वं कर्तुं न शक्यते। अदसोसेर्धातुदोमः इति सूत्रे असान्तस्य अदसः दात्परस्य ईदूतौ दस्य मश्च इति व्याख्यानं मुख्यं व्याख्यानमस्ति इत्यतः तत्र अदस् इत्यस्य सान्तत्वात् अत्र मुत्वं न स्यात्। अतः अमुष्यै इत्यादि न सिद्ध्यति इत्युक्तं। तत्र अत्र असुं कस्य स्थाने कृतं किम् असुं आदेशः अदा इत्यत्र टापः टाभ्यः आकारः अस्ति। नाम अन्त्यादेशः सर्वा इति विशिष्टः अदा इति विशिष्टः अस्ति तत्र अन्त्यस्य अस् इत्यादेशः भवति। इदानीम् अदस् इत्यत्र सान्तत्वात् अमुष्य इति न सिद्ध्येत् इति। तत्र शब्दरत्नकारः अमुष्यै इत्यादि न सिद्ध्येत् इति प्रतीकं स्वीकृत्य अमुष्यै इत्याद्येव न सिद्ध्येत् किन्तु अन्यदपि सिद्ध्येत् इति व्याख्यानं करोति। तस्य कः अभिप्रायः इति चेत् नाम अदसोसेर्धातुदोमः इति सूत्रे पक्षत्रयमस्ति वस्तुतः। इदानीं तु विवक्षितं तु पक्षद्वयमस्ति। एकम् असान्तस्य इत्येकः पक्षः अपरः असेः नाम त्यदाद्यत्वविषये एव मुत्वं भवति इत्येकः पक्षः। इदं द्वयं प्रकृते विवक्षितमस्ति। अतः व्याख्याभेदेन अत्र रूपद्वयम् इहापि स्यात्। नाम अमुष्य इति सिद्ध्यति अदस्य इत्यपि सिद्ध्यति। तच्च कथम् इति चेत् प्रथमम् अदस्य इति रूपसिद्धिस्तु इदानीम् उक्त एव। अमुष्य इति रूपं कथं सिद्ध्यति इति चेत् तत्र त्यदाद्यत्वविषये एव मुत्वम् इति यदा उच्यते प्रकृते त्यदाद्यत्वविषयत्वम् अस्ति इत्यतः अदस् इत्यस्याम् अवस्थायां त्यदाद्यत्वादिकं जातम् इत्यतः तत्र मुत्वं भविष्यति। एवञ्च अमुस् इदानीम् अदस् यै इति स्थिते इदानीं त्यदाद्यत्वविषयत्वं प्रकृते वर्तते इत्यतः अमु इति मुत्वं भविष्यति। ततः इदानीं सकारस्य षत्वं कथम् आदेशप्रत्ययोः इति सूत्रेण कर्तव्यं। तच्च कथम् इति चेत् आप्स्थानिकत्वेन इदानीम् अदा इत्यत्र यः आकारः वर्तते तत्स्थाने असुञ्जातः इत्यतः स्थानिवद्भावेन अस् इत्यस्मिन् प्रत्ययत्वं तदवयवस्य प्रत्ययावयवत्वं च सम्पन्नं सकारस्य प्रत्ययावयवत्वं सम्पन्नम् इत्यतः अमुष्यै इति रूपं सिद्ध्यति। एवम् अपरस्मिन् पक्षे असान्तस्य इति निषेधः क्रियते चेत् अदस्य इति सिद्ध्यति इति। तत्र अदस्य इति पक्षसिद्धविषये कश्चन एवं वदेत् इदानीं पूर्वं इदमस्ति मुत्वम् असिद्धं भवति इत्यतः पूर्वं विभक्तिकार्यं भवति इत्युच्यते। परं पूर्वं मुत्वं क्रियतां नाम अदा इत्यस्याम् अवस्थायां पूर्वं मुत्वं कृत्वा
तदनन्तरम् असुं क्रियताम् इति चेत् एवं नाम एवमस्ति नमुने इति सूत्रे न इति योगविभागः भवति योगविभागः इष्टसिद्ध्यर्थः इत्यतः प्रकृते अमुष्ये इति रूपसाधनाय पूर्वं मुत्वं कृत्वा तदनन्तरम् असुङादेशः क्रियताम् इति चेत् एवमपि वक्तुं न शक्यते कथञ्चित् नमुने इति योगविभागेन पूर्वं मुत्वं क्रियते चेदपि इदानीम् अमु इति जाते इदानीम् आवन्तत्वं नास्ति इत्यतः अत्र असुङादेशस्य प्रसङ्गः एव नास्ति एवं रीत्या अमुष्यै इति त्यदाद्यत्वविषये मुत्तम् इति पक्षे अमुष्ये इति सिद्ध्यति असान्तस्य मुत्तम् इति पक्षे तु अदस्य इति सिद्ध्यति इत्यतः अत्र अमुष्यै इत्यादि न सिद्ध्येत् इत्यस्य अमुष्यै इत्याद्येव न सिद्ध्येत् किन्तु अनिष्टं रूपमपि सिद्ध्येत् इत्यर्थः इति वस्तुतः शब्दरत्नकृतरीत्या तु स्वस्य सिद्धान्तं परेतु इत्यादि न भवति तन्मते अमुष्ये इति रूपमेव न सिद्ध्यति किमर्थमिति चेत् अमुष्ये इति रूपं कथं साधितं पूर्वं याट् क्रियते इत्युक्तं नाम अन्तरङ्गत्वात् पूर्वं याट् क्रियते अनन्तरम् असुं क्रियते इत्यतः तत्र इत्येवम् उक्तं वस्तुतः एवं वक्तुं न शक्यते किमर्थम् अत्र असुङः नित्यत्वमस्ति इदानीं याटि कृते अकृते च इदानीं ङे इति परतः वर्तते इत्यतः असुङादेशस्य निमित्तमस्ति ङिद्वचनं तत्तु कृताकृतप्रसङ्गित्वात् अत्र वस्तुतः अत्र नित्यत्वमस्ति इदानीं पूर्वं प्रतिपादितं नित्यापेक्षया इदानीं याटः अन्तरङ्गत्वं प्रतिपादितम् इदानीं नित्यत्वं कथं वक्तुं शक्यते इति चेत् वस्तुतः तस्य अन्तरङ्गत्वमस्ति चेदपि तदपेक्षया असुङः अपवादत्वमस्ति कथमिति चेत् याडवश्यकर्तृकप्राप्तौ आरभ्यमाणः असुङ् याटः बाधक एव भविष्यति इति कृत्वा अन्तरङ्गत्वे सत्यपि तत्र प्रयोजनं नास्ति अपवादत्वात् पूर्वम् असुङ् एव भविष्यति असुङि सति इदानीम् आवन्तत्वाभावात् तत्र याड् न भविष्यति याडापः इति सूत्रस्य आवन्तात् परत्वं ङिद्वचनस्य अपेक्षते सूत्रप्रवृत्त्यर्थम् इदानीं तु तन्न सम्भवति इत्यतः इदानीम् उच्यते उत्सर्गापवादयोः समानविषयत्वम् इति न्यायः प्रसिद्धः अस्ति इदानीं याडागमस्तु ङिद्वचनस्य नाम प्रत्ययस्य क्रियते असुङादेशस्तु प्रकृतेः क्रियते इत्यतः अनयोः मध्ये कथम् उत्सर्गापवादभावः कर्तुं शक्यते इति चेत् एवं नास्ति भाष्यकारैः स्पष्टमेव उक्तं विषयभेदेपि उत्सर्गापवादः भवति इति कुत्र उक्तमिति चेत् तत्र तिसृणाम् इति रूपसाधनावसरे भाष्यकारैः तत्र वार्तिककारैः तिसृणाम् इत्यत्र नुडागमः न प्राप्नोति इत्याशङ्क्य नाम अचिरादेशः यः अस्ति सः तिसृ आम् इत्यस्याम् अवस्थायाम् अचिरनुतः प्रसक्तः एवं ह्रस्वनद्यापोणिति नुडमि प्रसक्तः अनयोर्मध्ये किं भवति इत्याकाङ्क्षायां तत्र नुडागमः न स्यात् अचिरादेशः बाधकः अस्ति तत्र अचिरनुतः इत्यत्र गुणदीर्घोत्थानापवादः इत्यादिना तत्र विभक्तिविषये यद्यत् प्राप्तं प्रायः सर्वेषामपि रादेशः बाधकः भविष्यति इत्यतः रादेशः यः अस्ति सः नुडागमबाधकः भवति इत्यतः तिसृणाम् इति न सिद्ध्यति इत्याकाङ्क्षायां वार्तिककारेण एकं वार्तिकम् आरब्धं रादेशान्नुट् पूर्वविप्रतिषेधेन इति कौमुद्यामपि इदमेव प्रतिपादितमस्ति रादेशान्नुट् पूर्वविप्रतिषेधेन रादेशापेक्षया अत्र नुटः पूर्वविप्रतिषेधेन प्रवृत्तिः अङ्गीक्रियते इति वार्तिककारैः उक्तं तद् भाष्यकारैः खण्डितमस्ति कथं रादेशान्नुट् पूर्वविप्रतिषेधेन इत्यसङ्गतं किमर्थम् अनयोः विप्रतिषेधे सति पूर्वविप्रतिषेधेन इति तद् वक्तुं शक्यते इदानीम् अनयोः विप्रतिषेधः न रादेशस्य अपवादत्वात् तस्य सर्वापेक्षया बलवत्वमेव आगतम् अतः रादेशान्नुट् पूर्वविप्रतिषेधेन इत्यस्य प्रसङ्गः एव नास्ति तत् असङ्गतमेव इत्युक्त्वा तर्हि तिसृणाम् इति रूपं कथं साधयितुं शक्यते इत्याकाङ्क्षायां न तिसृ च तसृ इति निषेधात् ज्ञापकात् अत्र नाम यदि तिसृ आम् इत्यवस्थायां नुट् न स्यात् तथा सति नामी इति दीर्घस्य प्रसङ्गः एव नास्ति इत्यतः तद् दीर्घबाधक न तिसृ च तसृ इति सूत्रारम्भः यः अस्ति सः व्यर्थः सन् ज्ञापयति अत्र तिसृणाम् इत्यत्र इदं नाम अत्र नुडागमः प्रसङ्गः नुडागमः प्रवर्तते इत्यत्र न तिसृ च तसृ इति ज्ञापकेन साधितमस्ति तत्र वार्तिकखण्डनावसरे नाम रादेशान्नुट् पूर्वविप्रतिषेधेन इत्यसङ्गतम् इति वदता भाष्यकारस्य अयमभिप्रायः यत् इदानीं तत्रापि समाना स्थितिः तिसृ आम् इत्यस्यामवस्थायां रादेशस्तु तिसृ इत्यत्र ऋकारस्य जायमानः अस्ति नुडागमस्तु प्रत्ययस्य जायमानः अस्ति अत्र अयं यः रादेशः सः नुडागमस्य बाधकः अपवादत्वेन बाधकः इति भाष्यकाराः वदन्ति तेन ज्ञायते विषयभेदे व्यपवादत्वम् अस्माकं शास्त्रे अङ्गीक्रियते एव एवं तत्कर्तृक एकस्मिन् लक्ष्ये तत्तत्कर्तृक अवश्यप्राप्तौ आरभ्यमाणः विधिः इत्येतावदेव पर्याप्तमस्ति इत्यतः तावन्मात्रं प्रकृते वर्तते इत्यतः तद्भाष्योक्त्या अत्रापि समाना स्थितिः इदानीं अमुष्ये इत्यत्र तत्र इदानीं याटः यद् अन्तरङ्गत्व उक्तं तदपेक्षया असुङः अपवादत्वात् तस्यैव पूर्वं प्रवृत्तौ
इदानीम् आबन्धत्वाभावात् तत्र याटः प्रसङ्गः एव नास्ति अमुस् इति सिद्ध्यनन्तरमपि याटः प्रसक्तिः नास्ति आबन्धत्वाभावात् अतः अत्र वस्तुतः अमुष्य इति रूपमेव न सिद्ध्यति इत्यतः सर्वनाम्नः असुं च इति येन एवं न्यासः कृतः सः अत्यन्तम् असङ्गतः एव यद्यपि अस्यङादेशं कृत्वा अत्र रूपसिद्धिः कर्तुं शक्यते नाम अत्र किमस्ति याट् न भवति इत्येव क्लेशः परम् इदानीं याडापः इत्यत्र याट् वार्यते एव परन्तु अमुस् इदानीम् अदा इति तावन्तरूपं यदस्ति तस्याम् अवस्थायाम् अस्यङादेशः क्रियते चेत् अदस्य एवं यद्वा मुत्वे कृते अमुस्य इत्येतावत्पर्यन्तं सिद्ध्यति ततः विभक्तौ परतः तत्र वृद्धिः भविष्यति इत्यतः अस्यङादेशे सति इष्टं रूपम् अमुष्य इति रूपं साधयितुं शक्यते परं स्वरे वैलक्षण्यम् आगच्छति कथमिति चेत् अयम् अस्यङादेशः केवलं नाम अत्र पूर्वं त्यदाद्यत्वे सति पररूपं भवति इदानीं पररूपे सति ततः टापि अद आ इति अनयोः स्थाने सवर्णदीर्घः जातः तादृशदीर्घापन्न आकारस्य स्थाने जायमानः अयम् अस्यङादेशः अत्र सर्वस्यै इत्यत्र अन्तोदात्तत्वस्वरः इष्यते परम् इदानीम् आकारस्य उदात्तस्य स्थाने जायमानः अस्यङादेशः तत्र अच्द्वयस्य कदाचित् मध्योदात्तः अपि स्यात् इदानीं विनिगमनाविरहात् कस्य उदात्तत्वं कर्तव्यमित्याकाङ्क्षायां विनिगमनाविरहात् कदाचित् अन्तोदात्तः स्यात् कदाचित् मध्योदात्तः स्यात् अन्तोदात्तस्तु इष्यते एव मध्योदात्तस्तु नेष्यते अतः इदानीं कदाचित् दोषः स्यात् तद्वारणाय अस्यङिति न कर्तव्यम् इदानीं यथा न्यासः एव सर्वनाम्नस्याढ्रस्वश्च इति न्यासः एव साधुः इत्युक्त्वा विरमति